प्रजापते श्रेष्ठो देवानां वसुः सन्नः करत्यर्वदे सुगं मे चायमेष्ये ऋभ्यो नारिभ्यो भवे अस्मे सोमश्रियमधिरिदे सदस्सन्नां महिश्रवस्तु विभुक्तं मानस्सोमपरिवादो नारातयो जुहुरन्त आनन्दो वादे भज यास्ते प्रजा अमृतस्य परस्मिन्नां हृदस्य मूर्धानाभा सोमवेना भूषन् ते सोमवेदः शैलोरावृणीमहे गातुं यज्ञाय गातुं यज्ञपतये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जिगातु भेषजं सन्नो अस्तुद्धिपदे चतुष्पदे मधुवातारितायते मधुच्छरन्ति सिन्धवः माध्वेर्न सन्तोषधीः मधुनक्तमुतोकसो मधुमत्पार्थिवकुन्दरः मधुद्यौरस्तु नः पिता मधुमान्नो वनस्पतिर्मधुमाम् अस्तु सूर्यः माध्वीर्गावो भवन्तु नः ॐ शान्ति शान्ति शान्ति